ॐ श्री परमात्मने नमः। ॐ नमः श्री परमात्मने नमः। अथो नममोऽध्याय श्रीभगवान् उवाच ईद्वं तु ते गुह्योतमं प्रवक्ष्यमन्नसूयवे ज्ञानं विज्ञानसहितं यद्ज्ञात्वा मोक्ष्यसे अशुभात् राज्यविद्वा राजगुह्यं पवित्रमिदमुक्तमं प्रत्यक्षावगमं धर्मं सुसुखं कर्तुमवायम् अस्त्रोदधानपुरुष धर्मशास्त्रा परन्तप अप्राप्यो मां निवर्तन्ते मृत्युर्संसारवर्तने मया तदमिदं सर्वो जगद्व्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेष्वस्थितः न च मत्स्थानि भूतानि पश्यमि योगमैश्वरं भूतभिन्ना न च भूतस्थ मामद्भूतभावनः यथाकाशस्थितनित्वं वायु सर्वत्र गमहन् तथा सर्वाणि भूतानि मत्स्थानि तु पधारय सर्वभूतानि कौन्तेय प्रकृतियन्ति मामिकं कल्पक्षये पुनस्त्वानि कल्पादौ विसृजाम्यहं प्रकृतिं समवष्ट्यभ्यं विसृजामि पुनः पुनः भूतग्राममिमं कियत्सनवशं प्रकृतैर्वशात् न च मं तानि सकर्माणि निबोध्वन्ति धनञ्जय उदासीनवदासीनमसक्त्वं तेषु कर्मसु मया दक्षेण प्रकृति श्रूयते सचराचरं हेतूनानेन कौन्तेय जगाधिपरिवर्तते अवोजनन्ति मां मूढा मुनिसिंहतनुमाश्रितं परं भावो मोजानन्त ममो भूतमहेश्वरम् मोघाश मोघो कर्माणो मोघो ज्ञाना विचेतसः राक्ष्वासि मासुरीञ्चैव प्रकृतिं मोहिनीं श्रितः महात्मनस्तु मां पार्थ दैवीं प्रकृतिमाश्रितः अजन्तो नानमनसो ज्ञात्वा भूतादिमो वयं सततं प्रकृतयन्तो मां यातं तश्च दृढव्रतः नमोऽसतं तश्च मां भक्ता नित्ययुक्ता उपासते ज्ञानो यज्ञेन चापन्ने यजन्तो मामुपासते एकत्वेन पृथक्त्वे बहुधा विशतो मुखम् अहं क्रूतुरहं यज्ञ सदा होमौषधं मन्त्रोऽहमेवाज महोमग्निरहं हुतम् पिता अहम अस्य जगतः माता धाता पितामह वेदं पवित्रम् ओंकारो दीक्षां ययु एव च गोतिर्भर्त्वा प्रभु साक्षी निवास शरणं सुहेत् प्रभो प्रलयस्थान निधनं बीजमो वयम् तपामोहयो महं वर्ष निगृहानो मुत्सृजामि च अमृतं चैव मृत्युश्च सदोषाः अर्जुन त्रैविद्वां मां समापः भूतपापयज्ञरिष्टा सर्वगतिं पार्थवयन्ते ते मुपुण्यम् आसाद्य सुरेन्द्रलोकं असन्नति दिव्यं दिवो देवो भगन् ते त्वं भक्त सर्वलोकं
विशालं क्षीणे पुण्ये मर्त्यलोकं विश्वन्ति एवं त्रयीर्धर्म अनुप्रपन्नः गतागतं कामककमः लभन्ते अनो न चिन्तयन्तु मं ये जना पर्युपास्वते तेषां नित्यभियुक्तानां योगेक्षमो वहामि अहम् येऽपि अन्य देवता भक्ता यजन्ति श्रद्धया अनीताः तेऽपि मम एव कौन्तेयो यजन्ति विधिपूर्वकम् अहं हि सर्वयोगानां भक्ता च प्रभुरेव च न तु मामभिजनन्ति तत्तेन नातो चावयन्ति ते यन्ति देवव्रता देवान् पितॄन् यन्ति पितृव्रतः भूतानि यन्ति भूतेजा यन्ति मदयाजिनयोऽपि मम् पुत्रं पुष्पं फलं ताय यो मे भक्ता प्रयच्छति तदोहं भुक्तो प्रहितो मस्वानामि प्रयातात्मनः यत्करोषि यदोषन्वासि यजो योषि ददासि यत्तपोस्वासि कौन्तेय तत्कुरुषो मदर्पणम् शुभाशुभफलैरेवं मोक्षसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्ता मामुपैष्वसि सहोऽहं सर्वभूतेषु न मे देशयोऽस्ति न प्रियः ये भजन्ति तु मां भक्ता मयि तेषु चापहम् अपि चेत् सुदुराचारो भजते मामनाभाक् साधुरेव समन्त्यव्यो समोगावसति हि सः क्षिप्रो भवति धर्मात्मा शशोचान्ति निगच्छति कौन्तेय प्रतिजानाहि न मे भक्ता प्रणश्यति मां हि पार्थो व्यपश्रिता येयोऽपि सुतपापोयनय त्रेयु वैश्वास्तथा शूद्रा तथा योऽपि यन्ति परमाङ्गते किं पुनर्ब्रह्माणं पुण्य भक्तो राजर्षयस्तथा उनीतसुखं लोकोमीमं प्राप्यो भजस्व मम मनोमना भव मद्भक्त मद्याजिमं मनु नमस्कुरो माम वैश्वासि युक्तव मात्मानं मत्परायणः ओं तस्मादिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे राजविद्या राजगुज्य योगो नामोऽध्याय ओ हरि ओं तस्मात् हरि ओं तस्मात् हरि ओं।